सर्वेभ्यो दर्शकेभ्यः सविनयम् अभिनन्दनम्। वार्तावल्याः नूतनाङ्कमादाय समुपस्थिताः वयम्। अहमस्मि सत्यप्रिया। अहं चास्मि नारायणदत्तमिश्रः। सत्यप्रिये, दर्शकानाम् उत्साहेन स्नेहेन च प्रतीयते यद् वार्तावल्याः सौन्दर्यं हि दिनानुदिनं वरीवर्धते। वार्तावलीं तु आभूषयन्ति केन्द्रजत्रिज्या व्यासपरिधिप्रभागाः, यतः आभूषणैः एव सौन्दर्यं भूयोऽपि प्रदीप्यते। अयि आभूषणप्रिये, सुष्ठु भणितम्। अस्तु, आभूषणानि अतिरिच्य कुत्र लसते मौलिकं सौन्दर्यम् इत्यपि ज्ञायते? आम्, जानामि। अद्यतनं सुभाषितं खलु एतदेव विवृणोति। नरस्याभरणं रूपम्, रूपस्याभरणं गुणः, गुणस्याभरणं ज्ञानं, ज्ञानस्याभरणं क्षमा। मनुष्य का सौंदर्य उसके रूप में होता है और रूप को तो गुण ही अलंकृत करते हैं। ठीक इसी तरह गुणों का वास्तविक सौंदर्य ज्ञान में निहित होता है, जबकि ज्ञान की सुंदरता क्षमा में ही बसती है। Man's beauty lies in his qualities. Qualities are made beautiful by knowledge, and knowledge is beautified by kindness. विचारयामि यत् वार्तावली इति कार्यक्रमस्य नाम्नः अनुरूपम् अत्र वास्तविकं सौष्ठवं तु विविधवार्तानां प्रवाहे एव सन्निहितम् इति। अवश्यं। तर्हि वार्ताप्रियाः दर्शकाः अग्रे सरामः एतदेव सौष्ठवं प्रवाहि वार्तामाध्यमेन अनुभवितुम्। उज्जयिन्यां समायोज्यमानस्य सिंहस्थमहाकुम्भस्य द्वितीय पवित्रस्नाने दशलक्षजनैः क्षिप्रानद्याम् अवगाहनं कृतम्। अत्रावसरे उज्जयिन्याः निनौरास्थाने त्रिदिवसीय वैचारिकमहाकुम्भोऽपि समनुष्ठितः। साधुजनानां धार्मिकगुरूणां समवायेन सह नैके वरिष्ठनेतारोऽपि अत्र सहभागम् अभजन्त। वैचारिकमहाकुम्भस्य समापनसत्रे प्रधानमन्त्री नरेन्द्र मोदी, श्रीलङ्कायाः राष्ट्रपतिः मैत्रीपाल सिरिसेना च सहभागिनौ। प्रधानमन्त्रिणा मोदिना 12-वर्षीयः सबरी वेङ्कटनामा दिव्याङ्गबालः शुभकामना पुरस्सरं वर्धापितः। ध्यानास्पदमिदं यत् विशिष्टः बालोऽयं सुगम्य भारतीयाभियानक्रमे राष्ट्रियपुरस्कारेण अपि सम्मानितः। He discussed about his secret of his growth, and he also asked me about my dreams and ambitions, and I was asked to give a speech about Swami Vivekananda in Hindi and a story about a greedy fox in Sanskrit. संस्कृत भारतीय दर्शनमाधृत्य अनुसन्धानाय कर्णाटक संस्कृत विश्वविद्यालय बेल्जियमस्थ गेंट विश्वविद्यालयोर्मध्ये सहयोगपत्रं हस्ताक्षरितम्। एतदर्थं सहयोगसम्मतिः आदिशङ्कराचार्यस्य जयन्ती समारोहावसरे बेङ्गलूरु नगरे जाता। संघलोकसेवायोगेन 15,200 लोकसेवापरीक्षायाः अन्तिमपरीक्षाफलम् उद्घुष्टम्। तत्र दिल्ल्याः टीना डाबी प्रथमस्थानमवाप्य गौरवेण अन्विता। नोएडायाः शशाङ्क त्रिपाठी संस्कृतविषयमादाय पञ्चमस्थाने शोभितः। सौरमण्डले 10 वर्षानन्तरम् एका सुदुर्लभा खगोलीया घटना दृष्टिं गता। सूर्यं निकषा बुधग्रहः कृष्णबिन्दुरूपेण संक्रमितः एव लक्षितः। आध्यात्मिकतां ज्ञानागारत्वं च अवलम्ब्य भारतं निश्शेषेऽपि विश्वे प्रकाशस्तम्भरूपं। यदि च राष्ट्रं जगद्गुरुः तर्हि नूनमेव तत्र नैके ज्ञानवृद्धाः सद्गुरवः अपि स्युः। अवश्यं। तेषु एव ज्ञानवृद्धेषु कनिष्ठिकाधिष्ठितः आदिशङ्कराचार्यः कथं हि विस्मर्तुं शक्यः। दर्शकाः, जगद्गुरोः आदिशङ्कराचार्यस्य जयन्ती अचिरमेव समायोजिता। शङ्करो हि शङ्कराचार्यः। अवलोकयन्तु अत्र। भज गोविन्दं भज गोविन्दं गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज। अष्टम-नवम शताब्दकाले सनातनधर्मे ह्रासताम् आपद्यमाने सति इतरे धर्माः अस्योत्पाटनाय निर्मूलनाय च कृतश्रमाः आसन्। तदानीन्तने एव काले केरले कालडी ग्रामे आविरभवत् एको महापुरुषः आदिगुरुः शङ्कराचार्यः। सनातनधर्मस्य पुनरुत्थाने अस्य महती भूमिका अस्ति। धर्मश्चायम् अमुना पुनः प्रतिष्ठा पदवीमापादितः। वेदान्ते अद्वैतमतप्रणेता अयं महापुरुषः।
स्मार्तसम्प्रदाये आदिशङ्कराचार्यः भगवतः शिवस्य अवतारः प्रख्याप्यते। वयसः 8मे एव वर्षे शङ्करः 4 वेदेषु पारङ्गतः, 12 वर्षे सकलशास्त्रपारङ्गतः, 16 च वर्षे तेन ब्रह्मसूत्रेषु शङ्करभाष्यं विरचय्य निखिलमपि विश्वम् एकसूत्रे ग्रथितुं प्रयतितम्। तदीयः प्रयास एषः वस्तुतः मानवीयकल्पनातीतः एव प्रख्याप्यते। बाल्यावस्थायामेव विलुप्तपितृछत्रः शङ्करः बाल्यादेव सन्न्यासेऽनुरक्तः आसीत्। वेदान्तगुरोः गोविन्दपादाचार्यात् ज्ञानमधिगम्य असौ देशभ्रमणाय प्रातिष्ठत। क्रमेऽस्मिन् मिथिलानगरीं सम्प्राप्तिप्रसङ्गे शङ्कराचार्येण शास्त्रार्थसभायां लब्धप्रतिष्ठो विद्वान् मण्डनमिश्रः पराजितः। तथापि मण्डनमिश्रस्य पत्नी भारती कामशास्त्रविषयकं प्रश्नमेकम् उपस्थाप्य शङ्कराचार्यं पराजितवती। ततोऽनन्तरं शङ्कराचार्येण कामशास्त्रमधीत्य भारती अपि पराजिता। सनातनधर्मस्य पुनः संस्थापनार्थं श्रीमच्छङ्कराचार्येण देशस्य 4 दिक्षु पीठचतुष्कं संस्थापितम्। इमानि सन्ति प्राच्यां गोवर्धनमठः, प्रतीच्यां द्वारकापीठम्, उत्तरस्यां ज्योतिर्मठः, दक्षिणस्यां च शृङ्गेरी शारदापीठम्। ततः आरभ्यैव एषु पीठेषु शङ्कराचार्यपदपरम्परा दृढमूलास्ति। श्रीमच्छङ्कराचार्यप्रतिपादितसिद्धान्तानुसारं निर्गुणब्रह्मणा सह जीवात्मा अभिन्नतां भजते। वेदान्तगतैः च अयमात्मा ब्रह्म, तत्त्वमसि, प्रज्ञानं ब्रह्म चेत्येभिर्महावाक्यैः इदमेव अद्वैतं प्रमाण्यते। ब्रह्म सत्यं जगन्मिथ्या इति तथ्यं सविशेषं प्रतिपादयता श्रीमच्छङ्कराचार्येण शिव, पार्वती, विष्णु, गणेशादिदेवानां भक्तिरसाप्लावितानि नादसौन्दर्यालङ्कृतानि आशयगहनस्तोत्राणि विरचितानि। सौन्दर्यलहरी विवेकचूडामणिश्चेति रचनाद्वयी तदीयज्ञानप्रगल्भताख्यापिनी प्रकीर्त्यते। स्वीयान् अविखण्ड्यतर्कान् उपस्थाप्य शङ्कराचार्येण शैव, शाक्त, वैष्णवानां स्वमताभिमानाः उपशामिताः। पञ्चदेवोपासनञ्च प्रतिष्ठामापादितम्। सममेव ऐहिकजीवनयापनस्य समीचीनविधापि सरलसुगमरीत्या प्रबोधिता। नेयं सज्जनसङ्गे चित्तं, देयं दीनजनाय च वित्तं। भज गोविन्दं, भज गोविन्दं, गोविन्दं भज मूढमते। दर्शकाः, भारतीया संस्कृतिस्तु धर्मदर्शनज्ञाननिधिना सन्ततम् एव आप्लुता। न केवलं धर्मदर्शनादिग्रन्थैरेव अपितु गणितखगोलादिविज्ञानान्वितकृतिभिरपि भारतं पुराकालादेव गौरवान्वितम्। यद्यद् वस्तु इह तत्तद् गणितं विना नहि इति गणितविद्यायाः प्रामुख्यमेव प्रतिपादयति सद्यः एव इण्डियन् नेशनल् साइन्स् एकेडमी द्वारा युवा विज्ञान इतिहासविद् प्रशस्त्या पुरस्कृतः डॉक्टर के महेशः। नमस्कारः, वार्तावली दर्शकाः, अभिवादनम्। संस्कृतभाषा अतिप्राचीना भाषा कथ्यते। अस्यां च निहितं ज्ञानोदधिम् अनुसृत्यैव भारतं पुराकाले जगद्गुरुपदवीं प्रतिष्ठितमासीत्। अस्यां भाषायां न केवलं कला शास्त्रादिविषयाणामेव चर्चा, तत्र विज्ञान, गणित, रसायन, खगोलशास्त्रादिविषयाः अपि व्यापकतया विमृष्टाः सन्ति। संस्कृते विज्ञानस्य इतिहासविषयः वस्तुतः अनुसन्धानविषयोऽस्ति। तदर्थं चैव मुम्बईस्थे IIT इति भारतीयप्रौद्योगिकीसंस्थाने स्थापितमस्ति संस्कृतस्थ विज्ञाननिरूपणप्रभागः। तत्रैव कार्यम् आचरत्सु अन्यतमः युवा विद्वान् अस्ति डॉक्टर के महेशः। नमस्कारः डॉक्टर महेश महोदय, वार्तावल्यां भवते हार्दिकं स्वागतं व्याहरामि। सर्वान् नमस्करोमि। भवान् तु संस्कृत एंड हेरिटेज इनिशिएटिव
इत्यस्मिन् प्रभागे कार्यरतोऽस्ति। तत्रापि च विशेषतः गणितखगोलशास्त्रयोः अनुसन्धानविषये भवान् व्यापृतोऽस्ति। किमस्ति तत् सर्वं, कथं च भवतः रुचिः तत्र वर्तते? अद्यत्वे यद् वयम् अनुभवामः सौविध्यम् इत्यादिकम् अस्मत्पूर्वजानां परिश्रमस्य फलम् इति कथयितुं शक्यते। अस्मत्पूर्वजैः क्रान्तस्य मार्गस्य महत्तां कृतं परिश्रमम् आविष्कृतान् उपायांश्च यावन् वयं न जानीमः तावत् अस्माभिः तादृशं कर्म किमपि साधयितुं न शक्यते येन अस्मत्परवर्तिनः अस्मद्विषये गौरवम् अनुभवेयुः। अतः एतत् सर्वम् अस्माभिः ज्ञातव्यं, ज्ञापनीयं च। संस्कृते विज्ञानस्य इतिहासः इति विषयेण कः मतितार्थः वर्तते? अस्माकं देशे तु बहूनि शास्त्राणि आसन्, तत्र विशेषतः गणितस्य महान् आदरः आसीत् इति अस्माभिः ज्ञायते। सर्वाण्यपि शास्त्राणि अध्येतव्यानि, गणितस्य महान् आदरः आसीत् इति कैश्चित् वचनैः अस्माभिः ज्ञायते। यद्यद्वस्तु तत्सर्वं गणितेन विना नहि, गणितेन विना नहि, किन्तु तत् अध्ययनं सार्वत्रिकरूपेण जनमानसेषु नागतम्। ये आविष्काराः कृताः यूरोप् खण्डे कृताः इव। पुनः कैश्चन वैदेशिकैः उत्तमम् अध्ययनं कृतं, भारतीयैश्च उत्तमरीत्या विमर्शः कृतः, पुस्तकानि च प्रकाशितानि, किन्तु शिक्षणक्रमे तानि नागतानि इत्यतः सार्वत्रिकं परिज्ञानम् अधुना नास्ति। तर्हि कथम् एतत् सर्वं पुनः सार्वत्रिकं विधेयम्? एतस्मिन् क्षेत्रे यानि पुस्तकानि प्रकाशितानि सन्ति, यानि कार्याणि कृतानि सन्ति, तानि शिक्षणक्रमे आगन्तव्यानि सन्ति। पुनः तेषाम् अध्ययनं शैक्षिकक्षेत्रेषु कारणीयं च वर्तते। उदाहरणार्थं अस्माकं देशे महान्तः धुरन्धराः 19शताब्दात् आरभ्य अस्मिन् क्षेत्रे कार्यम् अकुर्वन्। पंडित बापुदेवशास्त्री, महामहोपाध्याय सुधाकरद्विवेदी, के.एस्. शुक्ला, सरस्वती अम्मा इत्यादयः एते सर्वे गणितज्ञाः, गणित इतिहासज्ञाः, गणितज्ञाश्च। एते धुरन्धराः बहूनि पुस्तकानि प्राकाश्यम् आनीतवन्तः, विश्लेषणं कृतवन्तः, किन्तु तेषां विषये ज्ञानं विज्ञानछात्रेषु एव नास्ति। वस्तुतः ये अस्मिन् क्षेत्रे प्रविशन्ति ते एव एतेषां विषये जानन्ति। अतः एतेषां विस्तृतम् अध्ययनम् अपेक्षितं, तस्य प्रचारः अपेक्षितः, शिक्षणक्रमे च तेषां नियोजनम् अपेक्षितम्। तर्हि किं पुरातनं यत् किमपि गणितज्ञानम् आसीत्, खगोलशास्त्रीयं ज्ञानं वा आसीत्, तत्सर्वम् आधुनिकशिक्षणपद्धत्या उत वा तस्यै उपयोगी ज्ञायते? वस्तुतः गणितशिक्षणं कथं भवेत् इत्यत्र महती चर्चा भवति। मैथमेटिक्स् एजुकेशन् इत्यस्मिन् विषये कथं छात्राः रुचिमन्तः भवेयुः एतदर्थं। गणित इति श्रुत्वैव सत्यं बिभ्यति जनः। तत्र भारतीयग्रन्थेषु उपपत्तिः कथम् आकर्षिका भवेत्, तत्र मनोज्ञतया कथं तत् दर्शनीयम् इत्यादीनि उदाहरणानि बहूनि उपलभ्यन्ते। उदाहरणार्थं भास्कराचार्यस्य सिद्धान्तशिरोमणौ गोलस्य पृष्ठफलं, सर्फेस् एरिया निमित्तं तस्य सूत्रस्य आनयनार्थं या उपपत्तिः दर्शिता, द्वे उपपत्ति दर्शिते तत्र। एकं तु गोलस्य वलयाकारेण खण्डनं, तत् क्रमशः तस्य गणना इति। वस्तुतः विस्तृतं विवरणं तत्र भास्कराचार्यः कथयति, बालावबोधार्थं दर्शयामि। अर्थात् बालमनस्सु कथं गणितं पाठनीयम् इत्येतत् तत्र मनोज्ञतया विवरणं कृतमस्ति। अन्यदेकं विवरणम् अस्ति, एकस्य आमलकस्य उपरि ये वप्राकाराः दृश्यन्ते तद्वत् गोलः प्रकल्प्यः इति। भवतः कार्यमेतत् शीघ्रातिशीघ्रं व्यापकताम् आयातु इत्येव कामना अस्ति मे। बहुशो धन्यवादाः डॉक्टर महेश महोदय। धन्योऽस्मि।
अहो साधु प्रतिपादितं गणितखगोलशास्त्रयोः इतिहासविषये आधुनिकयुगेऽपि डॉक्टर रामानुजनतः आरभ्य मञ्जुलभार्गवं यावत् इयमेव परम्परा वितन्यते। डॉक्टर रामानुजन तदीयमेव प्रेरणास्पदं कर्तृत्वं साम्प्रतं तु द मैन हू न्यू इन्फिनिटी इति अन्यतमचलच्चित्रमाध्यमेनापि लोकविश्रुतं। मया तु अचिरमेव अवलोकितं चलच्चित्रमिदं। तत्र च दर्शकेषु बहवो बालाः अपि दृष्टाः मया। चलच्चित्रदर्शकेषु नैके बालाः? आम्। मन्ये सुरुचिकरत्वात् अथ च ग्रीष्मावकाशस्य स्यात् प्रभावोऽयम्। बालेभ्यः खलु अयं मनोनुकूल आचरणकालः एव। आम्, एतस्मादेव अद्यतनं संस्कृतशिक्षणमपि बालानां मनोनुकूलतामेव ख्यापयति। नमस्कार। गर्मी की छुट्टियां यानी कि स्कूल से छुट्टी और ढेर सारी मौज मस्ती। इन गर्मी की छुट्टियों में बच्चों को गर्मी की तपिश के साथ साथ साल भर की स्कूल की पढ़ाई से भी छुटकारा मिल जाता है। तो आइए जानते हैं हम बच्चों से ही कि इस बार बच्चे अपनी गर्मी की छुट्टियां कैसे बिताने जा रहे हैं। आयन्तु बालाः नमो नमः। नमो नमः। तो बच्चों, सबसे पहले ये बताओ कि छुट्टी को संस्कृत में क्या कहते हैं? अवकाशः। बहुत अच्छे। और गर्मी की छुट्टी को? ग्रीष्मावकाशः। अति सुंदरम। तो सबसे पहले रिद्धि तुम बताओ, तुम इन गर्मी की छुट्टियों में क्या कर रही हो? मैं इस बार गर्मियों की छुट्टियों में कोलकाता घूमने जा रही हूँ। अरे वाह। अब इस वाक्य को हम संस्कृत में बनाना सीखते हैं। अहम ग्रीष्मावकाशे भ्रमणाय कोलकाता नगरम गच्छामि। अब तुम बोलो पूरा वाक्य। अहम ग्रीष्मावकाशे भ्रमणाय कोलकाता नगरम गच्छामि। अच्छा, तो वहाँ तुम क्या क्या देखने वाली हो रिद्धि? मैं वहाँ बिरला प्लानिटोरियम, हावड़ा ब्रिज और विक्टोरिया मेमोरियल देखूंगी। अरे वाह। अब इस वाक्य को संस्कृत में सीखें। जी। अहम तत्र बिड़ला तारामंडलम हावड़ा सेतुम विक्टोरिया स्मारकम च द्रक्ष्यामि। अब तुम बोल के बताओ। अहम तत्र बिरला तारामंडलम हावड़ा सेतुम विक्टोरिया स्मारकम च द्रक्ष्यामि। अब अक्षिता तुम्हारी बारी कि तुम इन गर्मी की छुट्टियों को कैसे बिताने जा रही हो? मैं 15 दिनों के लिए समर कैंप जा रही हूँ। अरे वाह। अब इस वाक्य को संस्कृत में बनाना सीखे। जी। अहम 15 दिनेभ्यः ग्रीष्म शिविरम गमिष्यामि। अब तुम बोल के दिखाओ। अहम 15 दिनेभ्यः ग्रीष्म शिविरम गमिष्यामि। और ये बताओ हमें कि वहाँ जाके तुम क्या क्या करोगी? मैं समर कैंप में रहकर रॉक क्लाइंबिंग और रिवर राफ्टिंग सीखूंगी। बहुत बढ़िया। लेकिन अक्षिता, अब इस वाक्य को संस्कृत में बोलना भी सीखते हैं। जी। अहम तत्र शिविरावासे शैलारोहणम साहसिक नौकायनम च करिष्यामि। अब तुम बोल के दिखाओगी। अहम तत्र शिविरावासे शैलारोहणम साहसिक नौकायनम च करिष्यामि। अब समृद्ध, तुम बताओ, तुम इन छुट्टियों में क्या कुछ नया करने जा रहे हो? क्या नया सीखने जा रहे हो? मैं तैरना और अभिनय करना सीखना चाहता हूँ। अरे वाह। लेकिन पहले तुम इस वाक्य को संस्कृत में बोलना सीखो। जी। अहम तु तरणम अभिनयम च शिक्षितुम इच्छामि। अब तुम बोल के दिखाओ। अहम तु तरणम अभिनयम च शिक्षितुम इच्छामि। बहुत सुंदर, बहुत बढ़िया। तो चलो बच्चों, कुछ शब्दों को फिर से दोहरा लेते हैं। जी। शिविरावासः कैंपिंग, शैलारोहणम रॉक क्लाइंबिंग, साहसिक नौकायनम रिवर राफ्टिंग। बहुत सुंदर। अभिनयः नाटक, तरणम तैरना। बहुत अच्छे। तो बच्चों, सीखी ना आज संस्कृत तुम लोगों ने? जी। तो बच्चों, आप सब भी गर्मी की छुट्टियों में खूब मौज मस्ती करें। पर स्कूल की छुट्टी का मतलब ये बिल्कुल नहीं कि पूरे दिन घर पर टीवी देखें या वीडियो गेम खेलते रहें।
बच्चों के लिए तरह तरह की कार्यशालाएं आयोजित की जाती हैं। उनमें जाएं, कुछ नया सीखें और कुछ नया करें और मज़े से आनंद पूर्वक अपनी छुट्टियां बिताएं। नमो नमः। शुभमस्तु। अहो, बालानाम अवकाशवृत्तिं विलोक्य अहमपि स्वबाल्यकालं स्मरामि, यदा नृत्यसङ्गीतद्वारा बहुशः समयं सानन्दं यापयामि स्म। अहं तु अन्त्याक्षरी स्पर्धा प्रिया। तेरे दर पर सनम चले आए, तू न आया तो हम चले आए। इदानीं गेयमे अक्षरेण एकारेण। एक लड़की को देखा तो ऐसा लगा जैसे खिलता गुलाब, जैसे शायर का ख्वाब। अरे, जैसे अन्ताक्षरीयं स्पर्धागीतं प्रति आपादिता, तदपि निर्णयघोषणादिने। परं कोऽस्ति अद्यतनः विजेता? नैकेषु स्पर्धागीतानुवादप्रेषकेषु अद्यतनो विजेता अस्ति इन्दोरनगरात् मनोहर जोशी। जैसे खिलता गुलाब, जैसे शायर का ख्वाब, जैसे उजली किरण, जैसे वन में हिरन, जैसे। अस्माकं स्पर्धागीतस्य अनूदिते संस्कृतसंस्करणेऽपि कियन् माधुर्यम् इति शृण्मस्तावत् तद्गीतम्। उत्वा कविर्भावितं यथा गीतातरणी, यथा रण्ये हरिज्योत्स्ना सहिता निशावासु चारुभाषा। देवालये दीपो दीपो यथा, कन्या में काम पश्यं तदा चिन्तयम्। कन्या में काम पश्यं तदा चिन्तयम्। कन्या में काम पश्यं तदा चिन्तयम्। उषारूपं यथा शीतकालोष्णता वीणा, कालं यथा वर्ण सारं यथा तेयं, लता वक्रता वीची क्रीडा यथा सुरभियुतोषित वायुर्यथा। कन्या में काम पश्यं तदा चिन्तयम्। विजेतृवर मनोहर जोशी महोदय, भूयो भूयः वर्धापनम्। इदं च उपायनम् उपाह्रियते भवते। द्वितीयं च उपायनं विजेतुमपि सज्जी भवन्तु भवन्तः। तदर्थं च किं तावत् अभिनवस्पर्धागीतम्? दर्शकाः, तद्गीतमस्ति हमको मन की शक्ति देना, मन विजय करे। मन विजय करे, दूसरों की जय से पहले खुद को जय करे। दूसरों की जय से पहले खुद को जय करे। हमको मन की शक्ति देना, मन विजय करे। दूसरों की जय से पहले खुद को जय करे। हमको मन की शक्ति देना। अस्य गीतस्य गेयतानुकूल मौलिकानुवाद प्रेषणाय अन्तिमोऽवधिः वर्तते अस्य मासस्य 23 दिनाङ्कः। निर्णयोद्घोषणा च तदनु 28 दिनाङ्के विधास्यति।
तदर्थं त्वरन्तां भवन्तः। अस्तु, सम्प्रति सर्यते भवदीयोत्साहप्रदायिनां पत्राणां समुल्लेखक्रमं प्रति। नागपुरतः श्री वरदमलगे महोदयस्य अनुरोधोऽयं यत् वार्तावल्यां संस्कृतस्य विज्ञानवैभवमपि दर्शनीयमिति। महोदय, अयं परामर्शस्तु विगतसप्ताहद्वयात् क्रियान्वितः। मुम्बैतः दिलीप मोघेवर्यः ब्रूते यत् यथा कदाचित् आङ्ग्लभाषां सम्यक् अवबोद्धुं राष्ट्रियम् आङ्ग्लभाषिकं वार्तापत्रम् आदर्शवत् मन्यते स्म, तथैव संस्कृतभाषां परिज्ञातुं वार्ताः वार्तावली च इति कार्यक्रमद्वयम् आदर्शरूपम्। एवमेव वार्तावलीं प्रति प्रेमयुतानां भवताम् आस्थायुता ईदृशी दृष्टिः सन्तिष्ठेत इति कामनास्माकम्। संवादक्रमे अधुना तु समापतिता प्रयाणवेला, परं वार्तावल्याः सरणिम् एवमेव वर्धयितुं संस्कृतिभ्यां संयुक्ताः पुनरपि आगमिष्यामः इति निवेदयन्तः विरमामो नमामो वयम्। कन्या मे काम पश्यं तदा चिन्तयन्, कन्या मे काम पश्यं तदा चिन्तयन्, यथा नैत्यन्मयूरः पुत्वा क्षौमेरजुत्वा अप्सरो गानं किं वा चन्दने दहनं कृत्वा शोधशृङ्गारा कत्वा रसवर्षणं मानो मदो मन्दं यथा कन्या मे काम पश्यं तदा चिन्तयन्, कन्या मे काम पश्यं तदा चिन्तयन्।